श्री राधा कृपा कटाक्ष श्री राधिकाय नमः। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्रपङ्कजे निकुञ्जभूविलासिनि व्रजेन्द्रभानुनन्दिनि व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि हमा कृपाकटाक्षभाजनं कदा करिष्यसि हमां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रबालज्वालपल्लव प्रभारुङ्ग्राणि कोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि हमां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलं प्रसङ्गभङ्गुरब्रुवा सुविभ्रमं शमं भ्रमं दृगन्तवाणपातने निरन्तरं वशीकृतं प्रतीतनन्दनन्दने कदा करिष्यसि हमां कृपाकटाक्षभाजनं। तडित्सुवर्णचम्पकं प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटि सारन्देन्दुमण्डले विचित्रचित्रसञ्चर चकोरशावलोचने कदा करिष्यसि हमां कृपाकटाक्षभाजनम्। मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज कामकेलिको विदे कदा करिष्यसि हमां कृपाकटाक्षभाजनम्। अशेषहावभावधीर हिरहारभूषिते प्रभूतसातकुम्भकुम्भ कुम्भिकुम्भसूस्तने प्रशस्तमन्दहास्यचूर्ण पूर्णसोक्षसागरे कदा करिष्यसि हमां कृपाकटाक्षभाजनम्। मृणालबालवल्लरी तरङ्गरङ्गदोलते लतागलास्तलोललील लोचनावलोकने ललल्लुलल्मिलन्मनोज्ञ मुग्धमोहनाश्रये कदा करिष्यसि हमां कृपाकटाक्षभाजनम्। सुवर्णमल्लिकाञ्चिते त्रिरेककम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तले प्रसूनगुच्छगुम्फिते। कदा करिष्यसि मां कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमानपुष्पमेखलागुण प्रशस्तरत्नकिङ्कणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डिका वरोहशोभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनेकमन्त्रनादमञ्जु नूपुरारवत्स्खलत् समाजराजहंसवंश निक्वणातिगौरवे विलोलहेमवल्लरी विडम्बिचारुचङ्क्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनन्तकोटिविष्णुलोक नम्रपद्मजार्चिते हिमाद्रिजा पुलोमजा विरञ्चिजावरप्रदे अपारसिद्धिवृद्धिदिग्ध सत्पदाङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मखेश्वरी क्रियेश्वरी सुधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते। इति मद्भुतस्तवं निशम्य भानुनन्दिनी करतु सन्ततं जनं कृपाकटाक्षभाजनम्। भवेत्तदैव सञ्चित त्रिरूपकर्मनाशनं लभेत्तदां व्रजेन्द्रशून् मण्डले प्रवेशनम्। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे कुञ्जभूविलासिनि ब्रजेन्द्रभानुनन्दिनि ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालज्वालपल्लव प्रभ्राङ्गुराणि कोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलं प्रसङ्गभङ्गुरभ्रुवा सुविभ्रमं शमं भ्रमं दृगन्तबाणपातने निरन्तरं वशीकृत। प्रतीतनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटि सारन्देन्दुमण्डले विचित्रचित्रसञ्चर चकोरशावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मदोन्मुदातिजोवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज कामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशेषहावभावधीर हीरहारभूषिते प्रसूतसातकुम्भकुम्भ कुम्भिकुम्भसुस्तने प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मृणालबालवल्लरी तरङ्गरङ्गदोर्लते लतागलास्यलोलनील लोचनावलोकने ललल्लुलल्मिलन्मनोज्ञ मुग्धमोहनाश्रये कदा करिष्यसि मां कृपाकटाक्षभाजनम्। सुवर्णमल्लिकाञ्चिते त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तले प्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमान पुष्पमेखला गुण प्रशस्तरत्नकिङ्कणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डिका बरोहशोभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनेकमन्त्रनादमञ्जु नूपुरारवस्खलत् समाजराजहंसवंश निक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचङ्क्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनन्तकोटिविष्णुलोकनम्रपद्मजार्थिते हिमाद्रिजा पुलोमजा। विरञ्चिजावरप्रदे अपार सिद्धिवृद्धिदिग्ध सत्पदाङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनं कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मखेश्वरी क्रियेश्वरी सुधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी प्रजाधिपे श्रीराधिके नमोऽस्तु ते। इति मद्भूतं स्तवं निशम्य भानुनन्दिनी करतु सन्ततं जनं कृपाकटाक्षभाजनं भवेत्तदैव सञ्चितं त्रिरूपकर्मनाशनं लभेत्तदा वजेन्द्रशून्यमण्डलप्रवेशनम्। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्रपङ्कजे निकुञ्जभूविलासिनि ब्रजेन्द्रभानुनन्दिनि ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालज्वालपल्लव प्रभारुराङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलं प्रसङ्गभङ्गुरभ्रुवा सुविभ्रमं शमं भ्रमं दृगन्तबाणपातने निरन्तरं वशीकृतं प्रतीतनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। तडित्सुवर्णचम्पकं प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटि शारदेन्दुमण्डले विचित्रचित्रसञ्चर चकोरशावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मदोन्मदातियौवने प्रमोदमानमण्डिते कलाविलासपण्डिते प्रियानुरागरञ्जिते अनन्यदन्यकुञ्जराज कामकेलिको विदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशेषहावभावधीर हीरहारभूषिते प्रसूतसातकुम्भ कुम्भ कुम्भिकुम्भ सुस्तनी प्रशस्तमन्दहास्यचूर्ण पूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मृणालबालवल्लरी तरङ्गदृङ्गदोलते लतागलाशलोलनील लोचनावलोकने ललल्लुलल्मिना मनोज्ञमुग्धमोहनाश्रये कदा करिष्यसि मां कृपाकटाक्षभाजनम्। सुवर्णमल्लिकास्थिते त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीदिदीप्तिते।